वक्रतुण्ड महाकाय कोटि सूर्य समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहैः ओम शांति शांति शांतिः हरिः ओम श्री गुरुभ्यो नमः हरिः ओम। धन्यवादः महोदय। इदानीं प्रारम्भं कुर्मः। अद्य तु विषयः कः इत्युक्ते इतोपि अधिकः अभ्यासः भवतु इति आशयः। अस्तु वा? शाणद् प्रत्ययानां विषये गतसप्ताहे दृष्टवन्तः खलु। अहं किं चिन्तितवती, प्रायः भवती संक्षेपरूपेण वक्तुं शक्नोति किं भवति इति। इत्युक्ते शाणज् प्रत्ययविषये किं वर्तमानकालार्थे उपयुज्यते, आत्मनेपथे रूपे उपयुज्यते, विशेषणविशेष्य भावे उपयुज्यते, त्रिकालेषु त्रिवचनेषु सप्त विभक्तिषु उपयुज्यते। न न न एकनिमिषं महोदय। कालः इत्युक्ते कालं कुत्र सूचयति? कालः लङ्लकारः, तत्र वर्तमानकालः तादृशः अस्ति खलु। परन्तु तत् प्रत्ययः शाणज् प्रत्यय योजयामः चेत् धातुतः तत् नामपदं भवति। अस्तु वा? विभक्ति वचनं लिङ्गम्। अस्तु, त्रिषु लिङ्ग अस्तु, गुणत्रयम् अस्ति नामपद। अस्तु अस्तु, इदानीं किं कुर्मः? इतोपि अधिक अद्य अभ्यासः भवतु इति आशयः। अनन्तरं तत्र पश्यतु, मान कुत्र मान भवति, कुत्र आन भवति इति संक्षेपेण तत्र धातु अन्ते अस्ति चेत् मानः। अस्तु, अनन्तरं न चेत् मुखामः आगमः भवति, नो चेत् न भवति। अस्तु वा? परन्तु तत्र रूपाणि विषये क्लेशः न भवति। किमर्थम् इत्युक्ते अकारान्तशब्दवत् अकारान्तशब्दवत् एव भवति। मानः भवति वा, मकारस्य आदेशः भवति वा न वा, तत्रापि भिन्नरूपाणि न भवति। अकारान्त अन्तः कः? अकारान्तः एव। अस्तु वा? अकारान्तरूपाणि एव तत्र भवति। सम्यक् वा महोदय? इदानीम् प्रथम अभ्यासं प्रति गच्छामः झटिति। तत्र एकनिमिषं स्लैड् शो करोमि चेत् तत्र इतोपि सरलः अस्ति खलु। अस्तु वा? प्रथमाभ्यासं दृश्यते भवती वदतु। इदानीम् एकनिमिषं तत्र किं करणीयम् इत्युक्ते, माता पच् धातुः अस्ति खलु। पच् धातु द्विकर्मकः। एकनिमिषं। पच् धातोः रूपं तत्र प्रथमाभक्त्याम् एव अस्ति। भवती सोपानं किं प्रथमाभक्तिरूपं स्वीकृत्य तत्र योजयतु। मानव आनव योजयतु। अनन्तरं तत्र पच्यमाना, पचति, क्षम्यतां, पचते, पच् धातुः उभयपदी धातुः, रैट्? पचति अपि भवति। सो पचते अस्ति चेत् पचते अकारः अस्ति, मकारः भवति। तदेव तत्र प्रथमसोपानं तत्र द्रष्टव्यम्। अकारः वा अकारः वा रूपं स्वीकरोतु। अनन्तरं विभक्ति, अनन्तरं लिङ्गं योजयतु। अस्तु वा? पचमाना माता मन्त्रम् उच्चारयति। अस्तु वा? कार्यं 100 वर्षाणि जीवेम।
कार्यं शतं वर्षामि जीवेम. ओके. कार्यं कार्यं आन it has to come on. आम् सम्यक् एव. प्रथमसोपानं किम्? आनव मानव क्रियते विशिष्ट क्रियमान कार्यं क्रियमाणं 100 वर्षाणि अजीवेम. ओके. नो क्रियते. ओके. एकनिमिषं चिन्तयतु. क्रियते इस् कर्मणि पदरूपं, कर्मणि पद क्षम्यतां कर्मणि प्रयोगरूपं महोदय. करोति क्रियते, परन्तु आत्मनेपदी कुरुते भवति खलु? कुरुते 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 अस्ति चेत् उकारः एव. सो मकारः न भवति, नकारः नास्ति खलु. कुरुते प्रथमपुरुष एकवचनरूपे कुरुते एव अस्ति. सो आन तत्र योजयतु. कुरुते कुर्वाण इति रूपं. प्रथमसोपानं किं? कुरुते अस्ति. कुरुते अस्ति चेत् तत्र उकारः. सो मकारः न भवति. कुर्वाण नत्वं भवति. किमर्थं? रेपः. सो कुर्वाण इति रूपं. तद् जानीमः. तत्र किञ्चित् ट्रिक् अस्ति तत्र. सो कर्तृप्रयोगे कर्तारम् अनुसरति खलु. कर्ता माता तत्र कर्ता अस्ति. सो पचमाना तत्र योजितवती. परन्तु तत्र कर्ता कः इति कथं जानीमः? तत्र क्लू अस्ति खलु. जीवेम. अहं ट्रिकि अहम् अवं वयं सम्यक् वयं कार्यं कुर्वाण सम्यक् 100 वर्षाणि जीवेम. बहु सम्यक् महोदय, बहु सम्यक्. सो जीवेम विधिलिङ्ग बहुवचनरूपम् उत्तमपुरुष. सो वयं सम्यक् रीत्या उक्तवती. अस्तु, दट्स् द ट्रिक् देर्. अध्याहृतमस्ति. सम्यक् अवगतं वा? किमर्थं क्रियते नास्ति? क्रियते इस् कर्मणि प्रयोगरूपम्. अस्तु वा? कुरुते भवति. ओके. देवी आयुधानि दा असुरान् मारयति. देवी आयुधानि धारयते. धारते. दादातुः अपि उभयपदिः एव. तत्र कथं भवति इत्युक्ते दत्ते ददते भवति. बहुवचने दत्ते भवति खलु प्रथमपुरुषे. उभयपदी ददाति इति परस्मैपदी भवति, परन्तु आत्मनेपदी दत्ते एव. सो देयर इस् नो अकारः. सो मकारः न भवति. दत्ते ददान एव. ददान असुरान् मारयति. इङ्गे देवी मारयति. ददाना देवी मारयति. देवी. बहु सम्यक्. चिन्ता मास्तु महोदय. सो रटनं यू हाव् टु रिमेम्बर् द रूपं, बट् अभ्यासेन अवगन्तुं शक्नोति. अस्तु, चिन्ता मास्तु. So you are getting exposed to different roopam. That's a good thing, kalu. Dadana, dadati, dadana. Dadatu, parantu smaratu ubhayapati roopam dadati prathama parasmaipadi bhavati, parantu datte bhavati admanipadi roopam. That's why you don't have a makara. Astu. Okay. Harichandraha satyam bru mahat kashtam Anubabuva. Harichandraha Ubhayapati Bruvanaha Bru
ब्रूवाणः महाकष्टम् अनुभूव बहु सम्यक् महोदय सो ब्रूते ब्रुवते ब्रू भवति खलु तत्र अकारः नास्ति बहु सम्यक् महोदय निर्धनाः धनं नितरां तुष्यन्ति निर्धनाः धनं लभ लभमान रूपं परन्तु लिङ्गं किम् धनं लभमानाः नितरं तुष्यन्ति बहु सम्यक् अस्तु इदानीम् एतत् वक्तुम् इच्छामि तुष्य कीदृश धातु जानाति वा तुष्यति कीदृश धातु मीन्स् दट् इस् परस्मैपदी धातु न तुष्य इत्युक्ते अर्थः कः तुष्यति मीन्स् सन्तोषं किमपि मोदति अस्तु वा तद् भवति अर्थः भवति चेत् अकर्मकः वा सकर्मकः वा तुष्यन्ति अकर्मक धातु बहु सम्यक् तत्र क्लेशः बहवः क्लेशः भवति तस्मात् एव नितरां किमपि तत्र नितरां निर्धनाः धनं that is nitaram other people कीदृशं पदं nitaram is pratyaya tatra no तत्र भ्रमः भवति कर्मपदम् इति मा चिन्तयतु किमर्थम् इत्युक्ते तुष्य धातु अकर्मक धातु नितराम् अव्ययपदं नितराम् इत्युक्ते अतीव किमपि कण्टिन्यू तादृशम् अतीव तुष्यति नितराम् is correct तुष्यति अकर्मक धातु अव्ययपदम् इति एक्साजरेट् how do we know that इति तत्र अव्ययपदम् न इति अहं जानामि अभ्यासेन एव महोदय तत्र क्रिया इट् इस् डिस्क्रैबिङ्ग् अबौट् द क्रिया सो क्रियया विशेषणमस्ति तत्र अस्तु वा ओके सो तत्र भ्रमः भवति so that's why you have to अभ्यासेन आगन्तुं शक्नोति परन्तु you have a clue there tushyati इत्युक्ते अकर्मकः धातुः so that it won't fit as karma there so what can it be it can be अव्ययपदम् अस्तु वा कार्यं साधयितुं प्लस् यत् वयम् उत्कोशं न दद्मः कार्यं साधयितुं ओके वयम् उत्कोशं न दद्मः उत्कोशं मीन्स् उत्कोचं खलु यत् तत्र न जानामि तत्र दृष्ट्वा वदामि उत्कोचं खलु अस्तु साधयतु इट्स् लैक् ब्रैब् ओके उत्कोशं ब्रैब् सो यतते अस्ति चेत् तत्र सरलं मकारः भवति खलु साधयितुं प्रयत् ओके वयम् उत्कोशं न दद्मः कार्यं साधयितुं यत् धातु प्रथमं मानव आनव स्वीकरोतु यतते सरलमेव मान भवति यतमानं वयम् उत्कोशं न दद्मः वयं ओके वयम् இருக்கிறதுனால प्रयत्नमानाः कार्यं साधयितुं प्रयत्नमानाः वयम् उत्कोशं न दद्मः बहु सम्यक् यत्न न भवति यत एव प्रयतमाना एव अस्तु प्रयतमाना यतते यतमान अस्तु वा मित्राणि मृ दृष्ट्वा को वा सहायं न कुर्यात् मृ धातु मित्राणि मृ
मृ धातु मृगानः मित्राणि दृष्ट्वा एकनिमिषं तत्र ट्रिक् ऐ विल् गिव् यू अ क्लू तत्र सामान्यतया आधिक्येन मारयति मारयति एव यु आर् फेमिलियर् वित् इट् बिकास् किमर्थम् इत्युक्ते निजन्तप्रयोगः यु आर् मेकिङ्ग् सम्वन् किल् परन्तु स्वयमेव मृतः भवति चेत् म्रियते आत्मनेपदी धातु रूपं कथं भवति म्रियते भवति अस्तु वा म्रियते भवति चेत् कथं भवति म्रियते न म्रियानः नो म्रियते अनन्तरं तत्र मानव आनव योजयतु म्रियते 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 देन मान म्रियमान सम्यक् सम्यक् सो डोंट गेट कंफ्यूज्ड दिस इज द राइट अप्रोच महोदय फर्स्ट म्रियमान म्रिय अस्ति ते पूर्वं किम् अस्ति म्रिय अस्ति म्रियमान ओके म्रियमान मित्राणि म्रियमान दृष्ट्वा को साहाय्यं न कुर्यात् म्रियमान कर्ता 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 न कुर्यात् सः मित्राणि म्रियमान दृष्ट्वा को न वा साहाय्यं न कुर्यात् कः कुर्यात् तद् भिन्नवाक्यम् अस्तु वा वाक्यद्वयं तत्र मित्राणि तस्य पदस्य विशेषणमस्ति खलु ओ मित्राणि देन् म्रियमाणाः मित्रं कीदृशं पदं मित्रं नपुंसकलिङ्गं म्रियमाणानि मित्राणि म्रियमाणानि दृष्ट्वा सम्यक् कः वा साहाय्यं न कुर्यात् भिन्नं वाक्यम् अस्तु वा कः अस्तु लघुवाक्यं विशेषणविशेषभावं मित्राणि तद् मित्राणि कर्ता फार् द मृ धातु अस्तु वा म्रियमाणानि अवगतं महोदय कः साहाय्यं कुर्यात् तत् भिन्नं कुर्यात् विधिलिङ्ग एकवचने अस्ति प्रथमपुरुषे किमर्थम् इत्युक्ते तत्र कः अस्ति अस्तु वा मां दृष्ट्वा अनुजौ सन्तेषेण स्कन्द समीपमागतौ मां दृष्ट्वा अनुजौ समीपमागतौ सो मां दृष्ट्वा अनुजौ अनुजौ इस् सन्तोषेण स्कन्द धातु स्कन्द ओके स्कन्दमानौ समीपमागतौ स्कन्दमानौ नाट् स्कन्द स्कुन्द अस्तु वा बहु सम्यक् स्कुन्दमानव एव बहु सम्यक् महोदय स्कुन्दमानौ अनुजौ किमर्थम् प्रथम द्विवचने अस्ति अनुजौ अनुजद्वयं धातु किम् अर्थः धातु धावनं कूर्दनम् ओके जम्पिङ्ग् शिष्यः वन्दते तं गुरुम् अभिनन्दति धावनम् इस् रन्निङ्ग् बट् स्कुन्द इस् जम्पिङ्ग् अस्तु वा जम्पिङ्ग् अस्तु शिष्यः वन्दते तं गुरुः अभिनन्दति ओके उदाहरणमस्ति वन्दमानं शिष्यं तत्र अन्यासु विभक्तिषु प्रथमविभक्त्यां तत् दृष्टवन्तः खलु इदानीम् अन्यासु विभक्तिषु तत्र द्वितीयायाम् अस्ति अस्तु वा विभक्तिः अपि का इति वदतु अस्तु वा वृष्टिः नितरां वर्धते तस्यां मा क्रीडत प्रथम विभक्तिः तस्यां सप्तमी विभक्ति सम्यक्
इदानीं किं करणीयं सोपानां किं वर्ध धातुः अस्ति वर्धधातु मानव आनव तद् प्रथमं चिनोतु वर्धते वर्धमानं वृष्टिः वर्धमान वर्धमाना वृष्टिः सम्यक् सम्यक् सोपानं सम्यक् वर्धमान अनन्तरं दृष्टिः वृष्टिः नितरां मा क्रीडत परन्तु तत्र सप्तमी विभक्ति योजनीयं तत्र खलु ओके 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 1 मिनिट् वर्धमान वर्धमानं रमा शब्दवत् वर्धमाने वर्धमानायां नितरां मा बहु सम्यक् महोदय वर्धमानायां ओके वृष्ट्यां तत्रापि वर्धते इति अकर्मक धातु तत्रापि नितराम् इति कर्मपदं नास्ति तद् अव्ययपदम् इत्युक्ते increasing it's going continuous वृष्टि means raining continuously तादृश अर्थः अस्तु अव्ययपदम् अस्ति ओके यशोदा कृष्णम् उलूकले बन्धयते तां गोप्यः आह्वयन्ति ओके यशोदा बन्ध्यते बन्ध धातु बन्धयमानं कृष्णम् अङ्ग कृष्णम् no not ताम् अस्ति खलु ताम् तम् अस्ति चेत् कृष्णं नो किमर्थं टङ्कणदोषः वा तं दोषः अस्ति खलु यशोदा न प्रायः कृष्णः एव तम् एव स्वीकुर्मः पुल्लिङ्गपदम् बन्धयमानं कृष्णं यशोदा उलुकुले गोप्यः आह्वयन्ति इस् इट् करेक्ट् सम्यक् एव तद् का विभक्तिः तत्र का विभक्ति सेकेण्ड् द्वितीया विभक्ति सम्यक् बन्धयमानं कृष्णं यशोदा उलूकले गोप्यः आह्वयन्ति तत्रापि यशोदा एव तत्र टङ्कणदोषः अस्ति अस्तु वा यशोदया उलूकुले ओके no यशोदा एव तत्र किमपि तत्र परिवर्तनं मास्तु ओन्ली किल कृष्णम् उलूकले यशोदा बन्धयते तत्र एव योजनीयम् अस्तु ओके ते वाक्यानि सम्यक् वाक्यद्वयम् अस्ति मिलित्वा एकवाक्यं शानति प्रत्ययम् उपयुज्य एकवाक्यं रचयतु तावदेव अस्तु वा ते वाक्यानि सम्यक् प्रयुञ्जते तेभ्यः किं ददानि ओके किं ददानि लोट् परस्मैपदी लोट् उत्तमपुरुषः रूपम् बहु सम्यक् एकवचनं बहु सम्यक् महोदय अस्तु ते वाक्यानि सम्यक् प्रयुञ्जते तेभ्यः विभक्ति का तेभ्यः किं ददानि दट् इस् चतुर्थी विभक्ति सम्यक् पञ्चमी अपि भवितुमर्हति परन्तु दानक्रिया अस्ति तेभ्यः ते वाक्यानि सम्यक् प्रयुञ्जते वाक्यम् ओके प्रयुञ्जमानेभ्यः तत्र क्लू अस्ति खलु युञ्जते बहुवचनरूपम् अस्ति ते किमर्थम् इत्युक्ते ते तत्र नकारः नास्ति खलु सो मानव भवति वा आन भवति वा
बहुवचने नकार नास्ति चेत् आन प्रयुञ्जानः प्रयुञ्जान प्रयुञ्जानः प्रयुञ्जानेभ्यः सम्यक् तावदेव तेभ्यः वाक्यानि सम्यक् किं ददानि बहु सम्यक् रूपाणि न जानाति क्लेशः नास्ति बट् यु हेव् अ क्लू देर् रैट् ते लघुवाक्यं किं ते प्रयुञ्जते तत्र बहुवचने अस्ति ते परन्तु नकारः नास्ति प्रयुञ्ज धातु किमर्थं किमर्थं वाक्यानि प्रयुञ्जते प्रयोगं कृतं युञ्ज प्रयोगम् ओके युवकः वृद्धान् सेवते तस्य साहाय्यं कुर्मः युवकः ओके तस्य सेवते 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 सेव्यमान वृद्धान् यकारः न योजयतु सेवते अस्ति चेत् सेव अनन्तरं मान तावदेव सेवमान सेव्यते यकारं योजयति चेत् तत्र कर्मणि प्रयोगः भवति खलु सेवते सेवमान एव सेवमान वृद्धान् वृद्धान् न युवकः एव तत्र द्रष्टव्यं सेवमान युवकः सेवमानस्य युवकस्य वृद्धान् साहाय्यं कुर्मः वा वृद्धां सेवमानस्य युवकस्य so the karma is for the सेवमानस्य युवकस्य साहाय्यं कुर्मः so that is here vayam adhyahritam and then the karma padam vruddhan is for the yuvakasya okay seva kriya asti kalu the karma padam of that seva kriya so you have to place it as vruddhan sevyamanasya because even though it is a mana shanajva tapratyeva tavatu pratyeva anantaram shatruva kimapi bhavatu they can technically get a karma padam astu va so because it is a kriya action sevate is a kriya sevamana asti api chetapi tata vruddhan is a karma of seva so you have to place it in that place vruddhan sevamana yogase iti yojaniyam वृद्धान् सेव्यमानस्य युवकस्य साहाय्यं कुर्मः पुनः एकवारं वदामि किमर्थम् इत्युक्ते तत्र सेवमान शत्रु शानज अस्ति परन्तु इट्स् आक्षन् ओके धातोतः तत्र अस्ति खलु अनन्तरं कुरु धातु अपि अस्ति करोति अपि अस्ति so how do you differentiate karma padam is for a correct which exact action so because the sevate or karma of sevate you have to place it next to the sevate so vruddhan sevamanasya yuvakasya avagatam va avagatam bhavati astu सैनिकः धैर्येण युध्यन्ते तैः देशः रक्षितः सैनिकः धैर्येण युध्यन्ते तैः देशः रक्षितः ओके सैनिकः युध्यन्ते क्रिया तत्र पश्यतु युध्यन्ते युद्ध धातु युध्यमान सम्यक् युध्यमानैः सैनिकैः धैर्येण देशः रक्षितः बहु सम्यक् अस्तु इदानीम् एतद् वक्तुम् इच्छामि क्लेशः भवति तस्मात् एव इदानीं वदामि तत्र युद्ध धातुः अस्ति खलु दिवादिगणः चतुर्थगणः अस्ति चेत् तत्र यकारः योजनीयं किमर्थम् इत्युक्ते तत्र that yakara is different from
karmani yakaraka. So in certain dhatus, okay, tatra chintayatu ganaha दशगणः सन्ति खलु तत्र विकरणप्रत्ययः इति अस्ति. So in fourth gana all the dhatus states vikarana-pratyaya. Anantaram only tin pratyaya bhavati. So chaturtha gane asti tatra darshishyami kidyati anantaram kim asti kim kutra. So don't get confused. Why I am saying this is when you have chaturtha gane asti chet tatra yakaraka bhavati. So like chipati chipyati tatra yakaraka asti kalu anantaram nrityati nritya dhatu api chaturtha ganata yakaraka tatra bhavati eva, but that's not a karmani prayoga. Yuddha tatra yojetu सुधादिगणः अस्तु वा दिवादिगणः क्षम्यतां चतुर्थगणे अस्ति चेत् तत्र विकरणप्रत्ययः यकारः भवति इति स्मरन्तु. अस्तु वा स्मरतु. अस्तु एकवारं तत्र युद्ध अस्ति खलु. अस्तु दिवादिगणः चतुर्थगणः. सो कर्तरि प्रयोगे एव यकारः तत्र भवति विकरणप्रत्ययः. So yudhya, so you have to place it after yudhya. It's not a karmani prayoga. So kimartham chaturtha gane yakaraha vikarana pratyayah bhavati. Asu va? Kid tatrapi kidyate api tatra kid api tatra pashyatu tatra api yakara. Kimartham kid dhatu asti kalu. Tatra api pashyatu. Correct. Kidyate. Divadi. So kidyate yakaraha bhavati. So you have to use the mana after the astu va? Astu. Astu. Samyak. So when you study, you find all these details, then you can connect the dots and then you will get familiar with the. Okay. Durjanaha vritta vivadante. Tebhyah duram gacchata. Durjanaha vritta duram tebhyah. Okay. Tatra vritta iti avyayapadam. Vritta ityukte anarthakam. Karanam vina. Anarthakam vivadam karoti. Vad dhatuhu parantu vi upasarga yojami chet vadati vivadante atmanepadi rupam bhavati. Astu va? Vivadante ityukte just vivadam krutava. samyak. Durjanaha vritta vivadante tebhyah duram gacchata. Vritta durjanaha, that is vivadan vritta tebhyah vivadamana vivadamanebhyah durjanebhyah vritta vivadamanebhyah durjanebhyah duram gacchata. Samyak. Astu va? Astu. Ka vibhaktihi tatra? Tebhyah duram gacchata. That is separation, fifth case. Samyak. Tatra kimartham ityukte panchami chaturthi samanam bhavati. Tatra tebhyahi parantu prasangah kaha danakriya asti tatra chaturthi. Tatra apadanam asti. Separated. So tatra panchami bhakti. Astu va? Tatra vritta iti karma padam nasti. Avya padam asti chet tatra kutrapi yojetum shaknumah. Tatra vibhakti rupani na bhavat. Vrityasti anarthakam iti arthaka. Avagatam va mahodaya? Avagatam bhavati. So pratipadasya vivaranam kim iti tatra chintayatu anantaram avagantum prayatanam karotu samyak jnanavardhanam bhavati. Astu va? Astu bhavati. Gacchata kidrisham rupam? Gacchata, that is madhyama purushaha ekavachana. No. Gacchata.
अध्याहृतम् अस्ति खलु कर्ता कथं किं भवति गच्छ गच्छ त्वं गच्छ योजयतु त्वं गच्छ यूयं गच्छत तत्र कर्ता योजयति चेत् सम्यक् तिष्ठति यूयं गच्छत अवगतम् मध्यमपुरुषे अहं योजनीयम् ओके गच्छत ओके सा नितरां खिद्यते तां सख्यः सान्त्वयन्ति सा नितरां खिद्यते नितरां तां सख्यः सान्त्वयन्ति तां का विभक्तिः अस्ति तत्र द्वितीया विभक्ति सख्यः सान्त्वयन्ते कीद्यन्तां तां नितरां प्रथमं रूपं कथं भवति किद्य किद्य अस्ति किमर्थं तत्र यकारः अस्ति चतुर्थगणः दिवादिगणः किद्य इति खिद्यमानां तां नितरां खिद्यमानां तां सख्यः सान्त्वयन्ति बहु सम्यक् तत्रापि खिद्यते इत्युक्ते किं दुःखम् अनुभवति खलु सो तदपि अकर्मकः धातुः तदपि भावः खलु भावः सूचयति तत्र अकर्मकः धातुः तत्रापि नितराम् अव्ययपदम् अस्तु वा ओके अतीव खिद्यमान सख्यः अवगतं वा महोदय ओके युद्धात् भिरवः पलायन्ते युद्धात् भिरवः पलायन्ते तेषां हननं न श्रेयसे भिरवः न भीति यस्य भीतिः अस्ति यस्य भीतिः अस्ति भीरु इति भिरवः गुरु शब्दवत् गुरु पलायन्ते तेषां हननं न श्रेयसे ओके युद्धात् तेषां पलायन्ते ओके पलायमान भिरवः युद्धात् तेषाम् ओके पलायमानं तत्र तेषां का विभक्तिः भिरूणाम तेषां सम्यक् गिरवाणा पलायमानं गुरूणां युद्धात् पलायमानं गुरूणां भिरूणां तेषां पलायमानं शुद्धमस्ति रामाणां भवति खलु रामाणां षष्ठीविभक्त्यां भवति पलायमान इति रूपम् अनन्तरं नाम योजयतु ओके पलायमानानां भीरूणां हननं न श्रेयसे भिरवाणां இல்ல குரு சப்தவத்து கதா பீரு क्षम्यतां भीरूणां बहु सम्यक् भीरूणामेव हननं न श्रेयसे ओके अस्तु वा महोदय अस्तु महोदय अनन्तरं कर्मणि प्रयोगं प्रति गच्छामः वा सम्यक् वा सम्यक् महोदय अभ्यासं कृतवती कृते अभ्यासम् इतोपि अभ्यासत्रयम् अस्ति सम्यक् वा महोदय इदानीं विरामं स्वीकुर्मः चेदपि सम्यक् ओके पित्रा धा अस्ति तत्र योजयामः पृथक् तत्र दीयमानाः वृद्धाः तावदेव कर्मणि कर्मणि अस्ति चेत् तत्र कर्मपदम् अनुसरति कर्मपदस्य विशेषणं भवति अस्तु वा तत् स्मर्तव्यम् ओके
त्वया कार्यं कृ कार्यं त्वया त्वया कृतं कार्यं त्वया कृतं कार्यं मीन्स् कृतमानं कार्यं कृत कृत कुर्मा कुर् It is a tricky. Kurute samyak eva kurutevum bhavati क्रियमाणं तत्र क्रियमाणं कर्मणि प्रयोगः अस्ति खलु क्रियमाण कर्मणि प्रयोगः क्रियमाणं कुर्वाण मीन्स् प्रश्नपदी वेद क्रियमाणं कार्यं सम्यक् मया कत् वार्ता मया कथ्यते भवति कर्मणि प्रयोगे कत् वार्ता कथ्य वार्ताव तत्र योजयतु मान योजयतु कथ मान कथय कथमाना वार्ता मया कथमाना वार्ता no कथ्यते भवति खलु रूपं कर्मणि प्रयोगे कथ्यमाना वार्ता one more thing in कर्मणि प्रयोगे मान सर्वदा भवति किमर्थं यते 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 रूपं भवति खलु तत्र अकारः अस्ति मान भवति कथ्यते प्रथमं स्वीकरोतु कर्मणि प्रयोग रूपं पाल् अस्ति खलु तत्र पाल्यते तत् स्वीकरोतु योजय मान धनिकः पाल्यमानः शुनकः पालयमानः धनिकेन तत्र कङ्गणदोषम् अस्ति धनिकः पाल्यमानः शुनकः प्रश्नं धनिकः अस्ति स्नुषया स्वश्रुः सेव् स्नुषया स्वश्रुः सेवते वरद् सेव तत्र तप्रति शुक्लं न सेव्यते भवति सेव्य तत्र मान योजयतु सेव्यमा ओके स्नुषया स्वश्रुः सेव्यमानः माना तावदेव तत्र स्नुषा इत्युक्ते डाटर् इन् लॉ आकारान्तपदं शीलिङ्गपदम् अस्तु वा स्नुषा परन्तु स्वशुः दीर्घ उकारान्त लैक् वधू शब्दवत् सो वधूः एकवचने श्वशुः भवति मीन्स् मदर् इन् लॉ अस्तु वा स्वशुः मीन्स् मदर् इन् लॉ एकवचने लैक् दीर्घ उकारान्त स्वशुः भवति सेव्यमाना अवगतं वा महोदय महोदय फोर्त् चतुर्थ प्रश्नं धनिकेन शुक्लं वदतु महोदय the fourth question धनिकेन शुक्लम् in the प्रश्नः it is written कङ्कणदोषम् अस्ति आमां सत्यं महोदय धन्यवादः धनिकेन सम्यक् कापी पेस्ट् ओके शिशुना क्षीरं पीयते ओके शिशुना क्षीरं ओके पीयमान क्षीरं पीयमानं शिशुना क्षीरं पीयमानं बहु सम्यक् प्रथमं सम्यक् रीत्या पीयते इति तत्र चित्वा अनन्तरम् अग्रे योजितं सम्यक् उक्तवती प्रथमं मानरूपं स्वीकरोतु अनन्तरं कर्मणि प्रयोगः तत्र ग्रा अस्ति खलु तत्र ग्राति इत्युक्ते जिग् जिघ्रति इति भवति जिघ्रति इति कर्तरि प्रयोगे भवति परन्तु कर्मणि प्रयोगे ग्रायते भवति अस्तु वा ग्रायते भवति चेत् ग्राय तत्र मान योजयतु बालकैः पुष्पं घ्रायते दट् इस् बालकैः पुष्पं
ग्राय ग्रायन्ते वरं ग्रायन्ते न न किमर्थं ग्रायते इति ग्रायते पुष्पं पुष्प ग्रा कर्मपदम् अनुसरति खलु पुष्पं नपुंसकलिङ्गपदं ग्रियमाणं बालकैः पुष्पं ग्रायमाणं सम्यक् सम्यक् ग्राय इत्युक्ते जानाति खलु अर्थम् अर्थः कः बाल ग्रायते पुष्पं टेकिङ्ग् पिकिङ्ग् न स्मेल्लिङ्ग् स्मेल्लिङ्ग् ग्रायते ग्रहणं ओके मुच् आरक्षेण बन्दी मुच् आरक्षेण बन्दी मुच्यते बन्दी मुच्यते आरक्षेण बन्दी बन्दी स्त्रीलिङ्गपदं खलु न स्वामिन् शब्दवत् बन्दिन् बन्दिन् शब्दवत् बन्धनं भवति स्वामिन् स्वामी ओके ओके बन्दी ओके आरक्षेण बन्दी मुच्यते मुच् धातु बन्दी मुच्यमाना आरक्षेण बन्दी मुच्यमाना माना किमर्थं बन्दिन् इति पुल्लिङ्गपदं खलु पुल्लिङ्गपदं मुच्यमानः सम्यक् स्वामी करेक्ट् पुल्लिङ्गपदम् ओके सम्यक् अवगतं वा महोदय अवगतं महोदय मुच्यमानः तत्र किं भवति इत्युक्ते तत्र उदाहरणम् अहं पश्य तत्र इदानीं तत्र क्षम्यतां लेखकः कथा लिक् इति अस्ति खलु पात्रचित्रणम् उत्तमम् अस्ति सो तत्र कर्मणि प्रयोगः कथं भवति प्रथमसोपानं किं लेखकः तृतीयाविभक्त्यां भवतु लेखकेन अनन्तरं कथा तत्र प्रसङ्गकः षष्ठीविभक्ति कथाया तत्र तस्य विशेषणं कथं भवति लिख्यते प्रथम स्वीकरोतु कर्मणि प्रयोगे अनन्तरं मान योजयतु लिख्यमान अनन्तरं कथा स्त्रीलिङ्गे अस्ति लिख्यमाना अनन्तरं षष्ठी लिख्यमानायां परतं लिख्यते रूपं कर्मणि प्रयोगरूपम् अनन्तरं लिख्यमान रूपं शानज् रूपम् अनन्तरं विभक्तियोजनं सम्यक् वा लेखकेन कथायां लिक् पात्रचित्रणम् उत्तमम् अस्ति उत्तमम् अस्ति इदानीं सोपानं किं कृषिकः तत्र तृतीयविभक्तिः कः कृषिकः कृषिकेन वर्ध 1 मिनिट् वर्धमानायां वाटिकायाम् उन्नताः वृक्षाः सन्ति बहु सम्यक् किमर्थं तत्र षष्ठिः तत्र पदस्य सम्बन्धः अस्ति ओके पदस्य वृक्षपदस्य सम्बन्धः वर्धमान वाटिका ओके ओके बालाः ज्येष्ठाः वन्द् प्रसन्नचिताः भवन्ति बालाः तत्र तृतीया बहुवचने तृतीया कथं भवति बालैः सम्यक् बालैः वन्द् धातु वन्दमानाः 1 मिनिट् कर्मणि प्रयोगे वन्दते वन्द्यते भवति खलु वन्द्यमानं बालैः वन्द्यमानं वन्द्यमानं ज्येष्ठान् प्रथम एव ज्येष्ठाः भवन्ति भूधातोः कर्ता एव तत्र ज्येष्ठ लघुवाक्यं किं ज्येष्ठाः भवन्ति अस्तु वा कर्ता प्रथमा विभक्त्याम् एव भवति खलु ज्येष्ठाः
तस्य पदस्य विशेषणं वन्द् धातुः अस्तु वन्द् शानज् Okay. शानज् प्रत्ययः अस्तु ज्येष्ठाः भवन्ति ज्येष्ठाः वन्द्यमानाः ज्येष्ठाः बालाः वन्द्यमानाः ज्येष्ठाः प्रसन्नचिताः भवन्ति बहु सम्यक् बालैः सम्यक् ओके वन्द्यमानाः ज्येष्ठाः ओके सः तेन we have to सः समयोज समाजसेवा कृ भवता अपि कुतः न क्रियते भवता समाजसेवा कृ कुतः न क्रियते समाजसेवा कर्मपदं तस्य विशेषणं कृ धातुः अस्तु वा कर्मपदम् ओके समाजसेवा लघुवाक्यं किं तेन क्रियते ओके कृ that is क्रियमाण ओके क्रियमाण समाजसेवा सम्यक् क्रियमाण समाजसेवा तेन क्रियमाण समाजसेवा भवता अपि कुतः न क्रियेत बहु सम्यक् ओके अवगतं वा अवगतं माता खाद्यं पच् काकः अपहृतवान् माता तत्र क्लेशः भवति क्रियत इति विधिलिङ्ग लकारः सो भिन्नवाक्यमस्ति भवता न क्रियेत तद् भिन्नम् अस्तु वा भवता अपि कुतः न क्रियते तेन क्रियमाणा समाजसेवा भिन्नम् अस्तु वा तेन क्रियते तेन समाजसेवा क्रियते अनन्तरं तेन क्रियमाणा समाजसेवा तादृशं भवति अस्तु वा महोदय ओके भवता अपि कुतः न क्रियते ओके माता खाद्यं पच् काकः अपहृतवान् मातः तृतीया माता मात्रा काकः काकः अपहृतवान् तद् भिन्नं तद् कुत्रापि तत्र न परिवर्तनं सो पच् धातुः पच्यते अपहृतवान् खाद्यं पदस्य विशेषणं खाद्यं ओके पचमानं खाद्यं पच्यते रूपं खलु कर्मणि प्रयोगे पच्यमानं खाद्यं काकः अपहृतवान् मात्रा पच्यमानं खाद्यं काकः अपहृतवान् बहु सम्यक् सोपानं किम् इत्युक्ते महोदय तत्र काकः अपहृतं तद् भिन्नम् अस्तु वा तत्र पच् धातोः शानज् प्रत्ययरूपं तत्र योजयतु अनन्तरं विशेषणं किं कस्य विशेषणं खाद्यम् इति कर्मपदस्य विशेषणम् अस्तु वा डोण्ट् गेट् कन्फ्यूस्ड् वित् द अदर् हाफ् आफ् द सेण्टेन्स् ओके माता खाद्यं पच्यते काकः अपहृतवान् सम्यक् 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 महोदय ओके दट् इस् द सेण्टेन्स् ओके आकाशवाणीः वार्ता प्लस् मया प्रतिदिनं श्रूयते ओके आकाशवाण्या आकाशवाण्या प्रचार्यमानं वार्तां कर्मणि प्रयोगे प्रचार्यमाना वार्ता प्रथमायामेव भवति खलु कर्मपदं सो वार्ता एव वार्ताशीलिङ्गपदं सार्यमाणा सो सार् धातु सार्यते भवति तत्र सार्य अनन्तरं मान योजयतु सार्यमाण
आकाशवाणी वार्ता प्रचारयति आकाशवाणी प्रचारयति मया प्रतिदिनं श्रूयते ओके आकाशवाणी प्रचार्यमान वार्ता मया प्रतिदिनं श्रूयते आकाशवाण्या कर्मणि प्रयोगः आकाशवाण्या अवगतं वा सो तत्र अर्थः अपि कः इति जानाति खलु महोदय अर्थं प्रसारयति मीन्स् स्प्रेडिङ्ग् hearing to the news daily which is by me okay सः विषयः कत् अनुसरणार्हः अस्ति सः विषयः सः विषयं कथयति अनन्तरं कर्मणि प्रयोगे कथं भवति तेन विषयः कथ्यते ओके तेन विषयः कथ्यते तेन कथ्यमानः विषयः अनुसरणार्हः अस्ति ओके बहु सम्यक् महोदय बहु सम्यक् अनुसरण इत्युक्ते किम् इति सर् धातुः सरति इत्युक्ते जस्ट् गोयिङ्ग् गच्छति इत्यर्थः परन्तु अनु तत्र योजयामः चेत् तत्र अर्हः फालोयिङ्ग् सम्यक् फालोयिङ्ग् अनन्तरम् अर्हः मीन्स् समर्थः योग्यः सो योग्यः अस्ति whatever information he is saying that is following artha yogyah bhavati astu va okay taha vastram dru प्राचीनमिव भाति सः वस्त्रं धारयति तेन ओके तेन दृ धातु ददाति गण फोर्थ गण दृ न दृ धातु धारति परन्तु कर्मणि प्रयोगे कथं भवति धारयति धारयते धारयते धारयमान निजन्त प्रयोगः महोदय तद् धारति धारयति परन्तु ध्रियते यते भवति खलु कर्मणि प्रयोगे धारति ध्रियते ओके ध्रियते सः ध्रियते ध्रियते ध्रियमाणं वस्त्रं सम्यक् सः तेन ध्रियमाणं वस्त्रं प्राचीनम् इव भाति बहु सम्यक् तत्र बा धातु इति विशिष्ट धातुः भाति इत्युक्ते कर्तरि प्रयोगः एव परन्तु तस्य अर्थः कः इति पश्यामः चेत् दृश्यते इति अर्थः अस्तु वा कर्मणिव तत्र सूचयति परन्तु कर्तरि प्रयोगः एव अस्तु वा भाति मीन्स् इति दृश्यते ओके भक्ताः हरिः सेव् धातु वरेण अनुगृह्णाति भक्ताः भक्तैः हरिः वरेण सेव्यमानः हरिः बहु सम्यक् महोदय सेव्यमानः हरिः वरेण अनु अभ्यासः लाभाय भवति खलु भवति इदानीं सम्यक् रीत्या बहु लाभाय भवति इदानीं मे लाभाय भवति भवत्याः चिन्तनस्य वर्धनं भवति इति अहं चिन्तयामि ओके खलु आं महोदय अन्तिम अभ्यासः एव अवशिष्टं तत्र किं करणीयम् इत्युक्ते तत्र तेन तत्र वेरि सिम्पल् इट् थिङ्ग्स् लिटिल् बिट् काम्प्लिकेटेड् सो विपरीतं तत्र कुर्मः तेन तत्र क्रियाद्वयम् अस्ति वन् इस् इन् शानज् रूपम् अदर् वन् इस् इन् लकार रूपम् अस्ति कर्मणि प्रयोगे अस्ति अस्तु वा
So you are Okay. just flipping. So tatra pashyatu tena uchyamanah shlokah maya smaryate. Astu va, instead of uchyamana, you are putting a lakara. Instead of uchya, both are in karmani. Astu va? So uchyate. Astu va? So maya smaryamana. Smaryate, you change it into shanaj, but the shanaj you are changing it into karmani. So parida tavadeva. Okay. The rest Okay, all okay. remain the same. Okay. आरक्षकैः रक्ष्यमाणं धनं लुण्डाकैः चोर्यते. ओके. धनं लुण्डाकैः चोर्यते. लुण्डाकैः, that is रक्ष्यमाणं धनं लुण्डाकैः. Only you have to focus on shanaji. You are changing it to karmani. Lat astu रक्ष्यमाणं. ओके. आरक्षकैः रक्षमाणं रक्ष्यते वर्णो चौर्यमाणं धनम सत्यं चौर्यमाणं धनं लुण्डाकैः रक्षते वा? सम्यक्. शुद्धं वा महोदय? You have to be careful with the karmani prayoga. Rakshyate yakarah bhavati. Astu va? लुण्डाकैः चौर्यमाणं धनम् आरक्षैः. ओके. So tatra lundanam yah lundanam karoti. Lundanam ityukte stealing, robbery. Lundakah astu va? Lundakah astu. ओके. भक्तैः श्रूयमाना हरिकथा प्रवचनकारेण उच्यते. श्रूयमाना उच्यते. भक्तैः हरिकथा उच्यते. அதனால हरिकथा श्रूयते. भक्तैः भक्तैः प्रवचनकारेण उच्यते. उच्यमाना हरिकथा प्रवचनकारेण उच्यमाना हरिकथा श्रूयते. बहु सम्यक् महोदय. So uchyate you are changing into mana, for which harikatha, and then Okay. you are shruyate you are changing. Bahu samyak. Okay. Avagatam महोदय? अवगतम्. गुरुणा बोध्यमानः ग्रन्थः छात्रैः अधीयते. गुरुणा बोध्यमानः ग्रन्थः छात्रैः अधीयते. ओके. छात्रैः गुरुणा अधीयमानः ग्रन्थः बोध्यते. बहु सम्यक् महोदय, सम्यक् रीत्या उक्तवती. बहु सम्यक्. अस्तु, तत्र इदानीम् एकं वक्तुम् इच्छामि. दीयते अधीयते अस्ति खलु, मीनिङ्ग् स्टडीङ्ग् इति अर्थः. ई धातुः पूर्वमेव उक्तवती. ई धातुः सर्वदा अधि इति उपसर्गः भवति. अधि इकारः प्लस् ई दीर्घः सवर्णः भवति. सो अधीयते. अवगतं वा? लास्ट् गतवारे तत्र अन्वेषणं करोति चेत् अधि इति अन्वेषणं करोति चेत् तत्र न लभ्यते. किमर्थं? धातुः ई एव. In that you have उपसर्ग अधीयते इति रूपं. मीनिङ्ग् स्टडीङ्ग् इति अर्थः. अस्तु वा? अस्तु महोदय. पूर्वमेव उक्तवती. गतवारे उक्तवती. भवता उक्ता. भवद्भिः रच्यमानानि वाक्यानि अस्माभिः अनुच्चार्यन्ते. भवद्भिः रच्यमानानि वाक्यानि अस्माभिः भवद्भिः अनुचार्यमानानि वाक्यानि रचयन्ते. शुद्धं वा महोदय? न बहु सम्यक् उक्तवती महोदय.
सम्यक् रीत्या उक्तवती रच्यन्ते भवति अस्तु वा रचयन्ति न रच्यन्ते ஏன்னா வாக்கியாनि तत्र अस्ति अत्र अस्ति सम्यक् सम्यक् अस्माभिः क्रियमाणानि कार्याणि जनैः श्लाघ्यन्ते जनैः अस्माभिः श्लाघ्यमानानि कार्याणि क्रियन्ते बहु सम्यक् तत्रापि कार्याणि अस्ति क्रियन्ते द्वयमपि बहुवचने भवति सम्यक् महोदय बहु सम्यक् ग्रामीणैः प्राप्यमानानि पत्राणि पत्रवितारकैः वितीर्यन्ते ग्रामीणैः प्राप्यमानानि पत्राणि पत्रवितारकैः वितीर्यन्ते ओके पत्रवितारकैः प्राप्यमानानि that is वितीर्यमानानि पत्रवितारकैः वितीर्यमानानि पत्राणि ग्रामीणैः प्राप्यन्ते बहु सम्यक् महोदय सरलतया करोति इदानीं बहु सम्यक् वितरणं करोति यः सः सः पत्रम् अस्ति पत्राणि खलु तत्र वितरणम् इस् डिस्ट्रिब्यूटर् आफ् पत्रिका डेलिवरिंग you can take this सम्यक् सम्यक् पित्रा प्रक्रियमाणः पुत्रः मात्रा अनुनीयते प्रक्रियमाणः मात्रा प्रक्रियमाणः पुत्रः पित्रा मात्रा अनुनीयते अनुनीयमानः पुत्रः मात्रा अनुनीयमानः पुत्रः पित्रा प्रक्रियन्ते किमर्थं बहुवचनं प्रक्रियते बहु सम्यक् पुत्रः तत्र अस्ति ओके प्रक्रियन्ते सम्यक् सो हृ धातुः हरति इत्युक्ते नयति इति समानार्थः एव नी धातुः अस्ति हृ धातुः अस्ति समानार्थः एव नयति मीन्स् कैरिङ्ग् हरति इस् आल्सो कैरिङ्ग् परन्तु तत्र द्वयमपि उपसर्ग तत्र अस्ति प्रहरति इत्युक्ते स्ट्रैकिङ्ग् बीटिङ्ग् आर् स्ट्रैकिङ्ग् सम्थिङ्ग् लैक् दट् सो प्रहरति पुत्रं लघुवाक्यं किं पिता पुत्रं प्रहरति इत्युक्ते he was beating or something अनु उपसर्गः तत्र योजयामः चेत् कंसोल् she was just दयां दर्शयति अस्तु वा कृपां दर्शयति कृपया तत्र करुणभावम् अस्ति करुण प्रदर्शयति अस्तु वा अस्तु महोदय सम्यक् मालाकारेण ग्रथ्यमानाः मालाः जनैः स्वीक्रियन्ते मालाकारेण ग्रथ्यमानाः मालाः जनैः स्वीक्रियन्ते जनैः स्वीक्रियमानाः मालाः मालाकारेण ग्रथ्यन्ते बहु सम्यक् उत्तमम् महोदय उत्तमं सम्यक् इदानीं समाप्तम् ओके अभ्यासद्वयं समाप्तं तत्र एकः श्लोकः अस्ति तत्र पठति वा पश्यामः अर्थः कः इति पश्यामः शङ्खप्रभं क्षीरमृणालवर्णम् उद्गच्छमानं यवभासमानं ददर्श चन्द्रं स हरिप्रवीरः पोप्लूयमानं सरसीव हंसम् शङ्खप्रभं क्षीरमृणाल
तत्र वाल्मीकिश्लोके हनुमान् तत्र सुन्दरकाण्डे किम् अभवत् तत्र लङ्कां प्रति गच्छति खलु तत्र चन्द्रस्य प्रकाशः कः इति तत्र दृष्ट्वा एकं श्लोकं तत्र वदति शङ्खः इत्युक्ते शेल् जानाति खलु तस्य प्रभावः तत्र शैनिङ्ग् शङ्खः शेल् हौ द शेल् इस् शङ्ख शैनिङ्ग् दट् इट्स् लैक् क्षीर मृणालम् इत्युक्ते लोटस् पीटल् दट् स्टेम् अस्ति खलु वर्णम् इत्युक्ते इट्स् लैक् पेल् वैटिश् तादृश कलर् अस्तु सो मृणालवर्णमिव तद् दृश्यते उद्गच्छमानम् इत्युक्ते गच्छ गम् धातुः तत्र उद् इति उपसर्गः अस्ति सो इट्स् रेसिङ्ग् सो उपसर्गकारणेन तत्र आत्मनेपदी भवति अस्तु गम् धातुः परस्मैपदी अस्ति चेदपि उद्गच्छ उद्गच्छमान आत्मनेपदी रूपं स्वीकरोति तत्र मान इति योजनीयं गच्छति गच्छ धातुः अनन्तरं रेसिङ्ग् दट् इस् इट्स् लैक् वि प्लस् अव प्लस् भासते तत्र इट्स् आल्सो भास इट्स् आल्सो शैनिङ्ग् भासमानम् इट्स् ग्लोयिङ्ग् अस्तु वा उपसर्गद्वयम् अस्ति छन्दस्य विशेषणम् अस्ति सो ददर्श कः ददर्श हनुमान् क्षम्यताम् अस्तु वा हनुमान् ददर्श अस्तु वा अनन्तरं हरि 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 इत्युक्ते तत्र वानरः हरि हरि वानराणां प्रवीरः वीरः किं कृतवान् क्लोलयमानं सरसै इति सरस् इति सरित्व शब्दवत् सरस् इति नपुंसकलिङ्गपदं तडाग नदी तडागः तादृशमस्ति सरस् सरसी सरांसि इति भवति परन्तु सप्तमी विभक्त्यां सरसि इति भवति सरसि प्लस् इव दीर्घ सवर्ण दीर्घ सरसि मीन्स् इन् दट् रिवर् हंसं प्लवते मीन्स् फ्लोटिङ्ग् प्लोवयमानमिव दृश्यते how the hamsa is floating in that river तादृशं चन्द्रस्य प्रकाशः अस्ति अवगतं वा महोदय अवगतम् अस्तु अनन्तरम् एतद्विषये किम् अन्य विषयः अपि वक्तुं इच्छति ददर्श लिट्लकार प्रयोगे तत्र द्वित्वं भवति इति स्मरन्तु अस्तु वा सो देयर इस् अ क्लू फॉर दैट and the dvitvam so tatra dadarsha dakara asti khelu darsha drishya dhatuh dadarsha asti chet dvitvam samanyateya you will get a clue it will be a litlakara bhutakala rupam darshayati astu va okay idanim katham prati gachamah correct darshayama dadarsha means darshayamasa एकमपि तत्र वक्तुम् इष्टवती लिट्लकार प्रयोगे तत्र किमपि अन्य तत्र दृश्यधातुः अस्ति खलु दर्शयामास इति चिन्तयामि ददर्श इति एपरूपं कर्तरि लिट्लकारे कर्तरि ओके अस्तु तत्र महाप्राणः अस्ति चेत् तत्र किमपि महाप्राणः भासते स्वीकुर्मः अनन्तरम् एक अन्य विषयः अस्ति तत्र महाप्राणः अस्ति चेत् द्वित्वं भवति खलु तत्र अल्पप्राणः भवति अस्तु वा बभौ तत्र पश्यतु महाप्राणः न भवति अन्य नियमः अस्ति सो लिट्लकारे द्वित्वं भवति परन्तु महाप्राणः अस्ति चेत् तत् पूर्वं तस्य अल्पप्राणः प भ राइट सो महाप्राणस्य द्वित्वं न भवति तस्य अल्पप्राणः एव भवति किमपि अन्यमपि तत्र पश्यामः वा च झ स्वीकुर्मः तत्र किं तत्र पश्यतु चकारः तत्र जकारः अस्ति चेत् अल्पप्राणः खलु महाप्राणः खलु चकारः अस्ति चेत् तत्र पश्यतु किमपि धातु स्वीकरोतु तत् लिट्लकारः पश्यतु तत्र जकारः एव भवति तस्य अल्पप्राणः अस्तु वा लिट्लकारे यु हेव् अ क्लू द्वित्वम् अस्ति चेत् सामान्यतया लिट्लकार प्रयोगः
परन्तु Okay. महाप्राणः अस्ति चेत् तत्र किमपि महाप्राणः तत्र तत्र वदतु परन्तु वर्गः अस्ति चेत् तत्र भिन्ननियमः अस्ति अकारः आदेशः भवति तद् इदानीं त्यजामः अस्तु वा तो बकारः अनन्तरं किमर्थं जकारः अनन्तरं ठकारः अपि पश्यामः ठकारः महाप्राणः खलु झटति महाप्राणः अस्ति चेत् कथं तत्र तद् No, इदानीं no. स्मरतु किम् अभवत् महाप्राणः अल्पप्राणः कदा झटति अहं तत्र ट खलु नाट् दिस् किमर्थं झटति तत्र टङ्कणं कर्तुं न शक्नोमि किमर्थं नाट् दिस् रैट् नो कथं किम् अभवत् इदानीम् अवगतं खलु महोदय अवगतं महाप्राणः अस्ति खलु द्वित्वं न भवति दट् बभूव अल्पप्राणः एव भवति आदिमवर्णे अल्पप्राणः अस्ति चेत् देन् द्वित्वं न भवति द्वित्वं भवति परन्तु तस्य अल्पप्राणः भवति तत्र पश्यतु झ इस् अ महाप्राणः च ओन्ली द अल्पप्राण आफ् ज वर्गस्य अल्पप्राणः एव द्वित्वं भवति द्वित्वं भवति परन्तु तत्र आदेशः भवति तस्य अल्पप्राणस्य आदेशः भवति अस्तु वा ओके झटति अनन्तरं किं पाप तत्र बा अपि तत्र पश्यतु बकारः भू अस्ति बभूव तत्र भू धातुः अस्ति खलु तत्र पश्यतु लिट् लकारे द्वित्वं भवति परन्तु तद् महाप्राणः सो बभूव एव भवति तस्य अल्पप्राणः कः ब अस्तु वा ओके अवगतं वा महोदय तत्र पश्यतु ऐ एम् ट्रैङ्ग् टु हेल्प् यू वित् द क्लू तत्र बभूव किमपि अस्तु आसीत् खलु कुत्रापि आसीत् बभूव इति आसीत् खलु सो तत्र द्वित्वं भवति अनन्तरं तस्य अल्पप्राणः महाप्राणः अस्ति चेत् तस्य अल्पप्राणः भवति अस्तु कुत्रापि आसीत् बभूव इति अस्ति खलु तत्र अहम् एतत् द्रष्टुं दर्शयितुम् इष्टवती तावदेव अस्तु महोदय इदानीं कथां प्रति गच्छामः वा समयस्य अभावः अस्ति परन्तु एतत् वा कथा ईर्ष्या कथा ईर्ष्या मगधराजः मणिभूषणः महाभारतकथाम् अतीव इच्छति स्म सः बहुवारं महाभारतकथां श्रुतवान् आसीत् न दृश्यते स्क्रीन् ओके निमिषम् महाराजः मणिभूषणः मणिभूषणः इति महाराजः आसीत् सः महाभारतं श्रुतवान् आसीत् सदा श्रुतवान् आसीत् सः तां कथां यस्मात् शृणोति तस्मै पारितोषिकरूपेण किमपि ददाति स्म he is honoring that सम्यक् कदाचित् मणिभूषणः युद्धाश्वम् आरुह्य उद्याने विहरन् आसीत् युद्धाश्वं मणिभूषणः sometimes he आरुह्य उद्याने विहरन् आसीत् अटनं विहरन् इत्युक्ते विहरति इत्युक्ते अटनं भ्रमति तदा विदूषकः पाण्डवानां स्वर्गारोहणबहस्य अन्तिमभागस्य कथां श्रावितवान्
स्वर्गारणस्य न दट् इस् क्षम्यतां तत्र टङ्कनदोषः अस्ति आरोहणम् आरोहणम् अस्तु वा आरोहण अस्तु वा भागस्य अन्तिमभागस्य कथां श्रावितवान् that is he heard the Pandavanam Swarga how they went to Swarga अन्तिमभागस्य महाभारतस्य अन्तिमभागस्य कथां श्रावितवान् श्रुतवान् इत्युक्ते हियरिङ्ग् श्राविताम् इत्युक्ते निजन्तप्रयोगः अस्तु वा शृणोति श्रावयति Shruti means you are hearing it. You are making somebody hear it. Vidushah told. He made him hear. That's Nijanta Prayoga. That's what. Vidushakaya kimapi paritoshikam datavyam iti chintayan Manibhushanah swakiyam vriddham ashvam Vidushakaya dattavan. Manipurabhushanah vriddha ashvah dadati. Anantaram Vidushah swagriham gatavan. Griham punargatavan. Antardine Vidushah padabhyam eva agatavan. Padabhyam antaridine Vidushah padabhyam eva agatavan. He came by walking. Tam drishtva Manibhushanah आश्चर्येण पृष्टवान् अश्वः कुत्र अस्ति किमर्थं पादाभ्याम् आगतवान् भवान् इति तदा विदुषः उक्तवान् प्रभो किमिति वदामि पाण्डवानां स्वर्गारोहण कथाभागं श्रुत्वा अश्वः अपि तेषां सेवार्थं गतवान् ओ प्रभा किमपि वदामि पाण्डवानां स्वर्गारोहण भागं श्रुत्वा अश्वः अपि तेषां सेवार्थं गतवान् इति ओके इत्युक्ते किं तत्र पश्यतु वृद्धः अश्वः दत्तः मया सः इदानीं मृतः इति विषयं विदूषकस्य कथनशैल्या ज्ञातवान् मणिभूषणः उत्तमम् अश्वं विदूषकाय दत्तवान् ओ ओके अवगतं महोदय भवत्याः पठनाभ्यासः सम्यक् अस्ति महोदय सरलतया पठति इदानीं ओके सम्यक् धन्यवादः all because of you and Ashtraseva classes अस्तु महोदय so तत्र he is saying oh the Vakya Shaili अस्ति oh the horse died instead of saying that what he said oh tadapi he went with them with Pandava मृतः अस्ति वृत्तः भवति तत्र अश्वः but he is telling तस्य कथन वाक्चातुर्येन सः राजकवि किम् उक्तवान् इति अवगतवान् अनन्तरम् अन्य पारितोषिकं दत्तवान् तावदेव तात्पर्यम् अवगतं महोदय सम्यक् अस्ति अस्तु महोदय इदानीं समापयामः वा मङ्गलश्लोकं वदतु महोदय सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ओम शांति शांति शांतिः श्री गुरुभ्यो नमः हरिः ओम धन्यवादः महोदय धन्यवादः महोदय वाक्यम् एव भव